नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। हरिः ओम्। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्यास्वरूपान्तां शारदां प्रणमाम्यहम्। यस्य विश्वसितं वेदाः यो वेदे भगवस्य विद्यते ब्रह्मे तमहं वन्दे विद्यातीर्थमहेश्वरम्। गुरूणां रामकृष्णपरमहंसानाम् अनुग्रहेण चाल्यमानायां व्याख्यानमालायां वेदस्य यथोक्तपरिषदं बोधितायां चर्च्यमानः विषयस्तावत् सम्प्रति वेदभागानां मन्त्राणां प्रामाण्यम् अर्थवत्त्वमस्ति सिद्धान्तिकं तदनु त्रिविधस्य तन्त्रब्राह्मणयोर्वेदनामधेयम् इति प्रतिपादितः यः भागः तयोः अन्यतरस्य मन्त्रस्य प्रामाण्यम् अर्थवत्त्वं च स्थिरीकृतं ब्राह्मणभागस्य अर्थवत्त्वमस्ति वा प्रामाण्यमस्ति वा सम्यगनुभवसाधनत्वाख्यं प्रामाण्यमस्ति वा इति शङ्कायां ब्राह्मणो द्विविधः विधिः अर्थवादश्च तत्र विधिरूपं ब्राह्मणमपि द्विविधम् अप्रवृत्तप्रवर्तकम् अज्ञातज्ञापकम् अप्रवृत्तप्रवर्तनम् अज्ञातज्ञापनम् इति द्विविधं फलं ब्राह्मणस्य इदम् उभयमपि न सम्भवति इत्याशङ्कां कृत्वा यतो हि द्रवीधुकवाग्वा इत्यादीनां प्रवर्तकत्वं नास्ति परस्परं विरुद्धार्थप्रतिपादनात् एवम् उदिते होतव्यम् अनुदिते होतव्यम् इत्यनयोः अपि प्रवर्तकत्वं नास्ति इत्यादि आशङ्का उत्थापिता। तदनन्तरम् अजाक्षीरस्य प्रशंसार्थम् अनाहुतिर्वा अनाहुतिर्वै जटिलास्य लघुदास्य इति प्रतिपादितम्। अतः प्रवर्तकत्वम् अस्त्येव निन्दापरतया योजनार्थं तथा व्याख्यानं नाम विरुद्धार्थतया वाक्यानि तत्र दृष्टानि तावतापि कर्तव्यस्य विषये संशयः नास्ति एव। अजाक्षीरेणैव होमः कर्तव्यः इति विषयः दृष्टः। तत्र अप्रवृत्तप्रवर्तकत्वं ब्राह्मणानां न भवति इति या आपत्तिः तस्याः आपत्तेः समाधिः दृष्टः अस्माभिः। एवं रीत्या यत्र यत्र विरुद्धार्थप्रतिपादकानि वाक्यानि दृश्यन्ते तयोः पुरुषभेदेन व्यवस्था कल्पनीया। अथवा स्तुतिपरतया योजना कर्तव्या
इति विषयः दृष्टः। तत्र अज्ञातज्ञापकत्वं ब्राह्मणस्य अस्ति। द्वितीयं विधिरूपस्य ब्राह्मणस्यैव विधित्वमापन्नस्य ब्राह्मणस्यैव द्वितीयप्रकारः पैसा। हा, अज्ञातज्ञापकत्वं न सम्भवति। आत्मा वा इदमेक एव अग्र आसीत् इति ऐतरेयिणः आमनन्ति। असद्वा इदमेक एव अग्र आसीत् इति तैत्तिरीयाः आमनन्ति। अनयोर्विरोधः इत्येतावत्पर्यन्तं दृष्टं। तदनु सम्प्रति शक्यते। तत्र अधिरात्रविषयेऽपि विरोधः दर्शितः। तत्र उक्तं पूर्वमीमांसाशास्त्रमस्ति चेत् ईदृशी शङ्कैव नोत्पद्यते। अश्रुतमीमांसावृत्तान्तस्य तदैव शोभते ईदृशी शङ्का इत्युक्तम्। एवं ज्योतिष्टोमेन स्वर्गकामो यजेत इत्यत्रापि स्वर्गः नोत्पद्यते खलु इति चेत् स्वर्गजनकम् अपूर्वमुत्पद्यते यागे जाते इति प्रतिपादितम्। तद्वत् उत्तरमीमांसायां प्रथमाध्यायस्य चतुर्थपादे कारणत्वेन च आकाशादिषु यथा व्यवदिष्टोक्तेः इत्यस्मिन् सूत्रे जगत्कारणे परमात्मनि श्रुतिविप्रतिपत्तिः निराकृता। श्रुतिविप्रतिपत्तिः नाम इयमेव आत्मा वा इदमेक एव अग्र आसीत् इति आत्मनः जगत्कारणत्वं तस्मादुत्पत्तिः जगतः इति। असद्वा इदमेक एव अग्र आसीत् इति असतः सदुत्पत्तिः इति वादः। तर्हि अनयोः श्रुत्योः परस्परं विरोधः दृश्यते इति विप्रतिपत्तिः सा निराकृता। कारणत्वेन च आकाशादिषु यथा व्यपदिष्टोक्तेः इति ब्रह्मसूत्रभाष्ये। द्वितीयाध्यायस्य प्रथमपादे आरम्भणाधिकरणे तु असद्व्यपदेशान् नेति चेन्न धर्मान्तरेण वाक्यशेषात्। असदिति व्यपदेशः अस्ति। असदिति व्यपदिष्टः व्यपदिष्टं यद्ब्रह्म असत्पदेन व्यपदिष्टं यद्ब्रह्म तस्मात् ब्रह्मणः जगतः उत्पत्तिः इत्याशङ्कायां तथा न धर्मान्तरेण असत्त्वरूपः यः धर्मः तादृशधर्माक्रान्तेन यः उत्पत्तिः इति न अन्यः धर्मः धर्मान्तरम् तस्मादेव जगतः उत्पत्तिः तत् कथं वाक्यशेषात् इति सूत्रे असद्व्यपदेशान् न इति चेन्न धर्मान्तरेण वाक्यशेषात् इति सूत्रे तैत्तरीयवाक्यगतस्य असच्छब्दस्य न शून्यपरत्वं किन्तु अव्यक्तावस्थापरत्वं निर्मितम्। असच्छब्दात् शून्यम् इति शून्यवादः उपस्थाप्यते इति न मन्तव्यम्। अव्यक्तावस्थायाम् असत्त्वेन ब्रह्मोपदिश्यते। व्यक्तावस्थायां तु सत्त्वं भवत्येव, अव्यक्तावस्थायाम् असत्त्वेन अस्ति इत्यतः ताम् अवस्थामादाय असच्छब्दप्रयोगः तत्र कृतः। असत्योपदेशान्न इति चेन्न असत्शब्दस्य न शून्यपरत्वं किन्तु अव्यक्तावस्थापरत्वं निर्मितम्। तथा जैमिनिः चोदनासूत्रे विधिवाक्यं धर्मे प्रमाणम् इति प्रतिज्ञाय यद्विधिवाक्यं तद्धर्मे प्रमाणं भवति इति प्रतिज्ञां कृत्वा औत्पत्तिकसूत्रे तत्प्रामाण्यं समर्थयामास। व्यासोऽपि शास्त्रयोनित्वादिसूत्रे वेदान्तानां ब्रह्मणि प्रामाण्यं प्रतिज्ञाय तत्तु समन्वयादित्यादिसूत्रैः समर्थयामास। तस्मात् अमीमांसकस्य तव पूर्वोक्तस्थाण्वन्धन्यायः दुष्परिहारः। अतो विधिभागस्य प्रामाण्यम्। अमीमांसकस्य इत्यनेन
उभयोः सङ्ग्रहः कृतः। मीमांसामधीते वेदवा मीमांसकः, पूर्वमीमांसा उत्तरमीमांसा, उभयोः सामान्येन ग्रहणं कृतम् अमीमांसकः। भवान् न मीमांसकः, अतः अतिरात्रग्रहणविषये विरोधः प्रतीयते इति आपत्तिः त्वया कृता। एवम् आत्मा वा इदमेकैवाग्रासीत् असद्वा इदमेकैवाग्रासीत् इत्याभ्यां वाक्याभ्यां विरुद्धार्थः प्रतीयते इति या आपत्तिः त्वया प्रदर्शिता तया ज्ञायते मीमांसादर्शनं न दृष्टम् उक्त्वा त्वया कश्चन न्यायः आदौ प्रदर्शितः। नैष स्थानोरपराधः यदेन अन्धो न पश्यति। अन्धः कश्चित् स्थाणुना पतितश्चेत् तर्हि पतने कारणं स्थाणुः सः स्थाणोरपराधः न भवति। यः कश्चित् चक्षुष्मान् पश्यति ततः मार्गान्तरे गच्छति, न पश्यति इत्यतः पतति। तद्वत् अन्तर्भागस्य ब्राह्मणभागस्य वा प्रामाण्यमस्त्येव। मीमांसादर्शनाद्यभावात् तव विप्रतिपत्तिः जायते इत्यतः तत् अप्रमाणम् इति न वर्णनीयम्। अतः ब्राह्मणे द्विविध्यं ब्राह्मणस्य विधिः अर्थवादश्च इति। तत्र विधिवाक्यस्य प्रामाण्यं नास्ति इति या आशङ्का, तस्याशङ्कायाः परिष्कारः सम्यक् कृतः इत्युक्त्वा अग्रे अर्थवादभागस्य प्रामाण्यं व्यवस्थापयितुम् आरभते। अर्थवादभागस्य प्रामाण्यं महता प्रयत्नेन श्रीमद्भिः समर्थयामः। तत्रापि पूर्वपक्षसूत्राणि सिद्धान्तसूत्राणि इति दृश्यन्ते। यथा मन्त्रप्रामाण्यविषये सूत्रोपन्यासपूर्वकं सूत्रनिबन्धपूर्वकं व्याख्यानमकारिषि भाष्यकारः, एवमत्रापि पूर्वपक्षसूत्राण्यादौ उपन्यस्य ततः सिद्धान्तसूत्राणि वदति अर्थवादस्य प्रामाण्यविषये। तत्र आदौ प्रथमं सूत्रं तत्र पूर्वपक्षसूत्र इति आम्नायस्य क्रियार्थत्वात् आनर्थक्यम् अतदर्थानाम् तस्माद् अनित्यमुच्यते। आम्नायस्य वेदस्य क्रियार्थत्वात् प्रवर्तकत्वम् अपेक्षते। याङ्कांशि क्रियां बोधयति तदनन्तरं तस्मिन् प्रवर्तयति यस्मात्। अतः आम्नायस्य क्रियार्थत्वात् क्रियाप्रयोजनत्वात् आनर्थक्यम् असदर्थानां तस्माद्वाक्यात् क्रियाप्रतीतिः न जायते, क्रियाबोधकत्वं नास्ति, प्रवर्तकत्वं नास्ति, तद् अनर्थकमेव, तस्य यदि फलं नास्ति। यतः फलं नास्ति अतः अनित्यम् इत्युच्यते। अत्र अनित्यत्वमपि कीदृशमिति अत्रैव ग्रन्थे आगच्छति। आम्नायस्य सर्वस्यापि क्रियाप्रतिपादनाय प्रवृत्तत्वात् अक्रियाप्रतिपादकानां यस्माद्वाक्यात् क्रिया न प्रतीयते अक्रियाप्रतिपादकानाम् अर्थवादानां ये अर्थवादाः सन्ति ते क्रियाप्रतिपादकाः न भवन्ति। यतः अक्रियाप्रतिपादकानाम् अर्थवादानां नास्ति कश्चित् विवक्षितः स्वार्थः। तत्र स्वार्थः एव नास्ति। यतः स्वार्थः नास्ति इत्यतः तेषां प्रामाण्यं नास्ति, प्रामाण्याभावात् अनित्यत्वम् इति। ते च अर्थवादाः एवम् आम्नायन्ते।
केवलम् अर्थवादः इति चिन्तये कीदृशः अर्थवादो नाम कीदृशः किं विवक्षितं किम् उबोधयिषितं भवता अर्थवादः चेत् तत्र उदाहरणं यच्छति सोरोदीत् यदरोदीत् तद्रुद्रस्य रुद्रत्वम् रुद्रत्वं नाम किम् इति चेत् सः अरोदीत् यदः अरोदीत् यदरोदीत् तद्रुद्रस्य रुद्रत्वम् रुधिरश्रुविमोचने इति धातुः रुद्रत्वं नाम रोदनकर्तृत्वम् इति रीत्या प्रतीयते अस्मात् वाक्यात् किं भवति कीदृशः अर्थः जायेत अस्य युक्तत्वं भवति वा इति चेत् नास्ति एव अतः यदरोदि तद्रुद्रस्य रुद्रत्वम् इति ज्ञानेन इदम् अस्मान् किं प्रेरयति किं बोधयति नापि अज्ञातं ज्ञापयति यदरोदि तद्रुद्रस्य रुद्रत्वम् इति वाक्यात् किम् अस्मान् अप्रवृत्ते कर्मणि तस्मिन् कर्मणि अस्मान् प्रवर्तयति इदम् वा किं वा अस्मान् बोधयति इदम् नापि क्रिया बोध्यते इति हेतोः अतदर्थानां क्रियार्थकत्व अभावात् आनर्थक्यम् एवं स आत्मन वपाम् उदखिदत् आत्मनः वपाख्यम् अवयवविशेषम् उदखिदत् निष्कासितवान् इत्यर्थः अस्ति ईदृशं क्वचित् सम्भवति वा कश्चित् पुरुषः आत्मनः वपाम् उत्साहितुं समर्थः वा सः तदनन्तरं जीवति वा तर्हि इदं वाक्यम् अस्मान् प्रति किं बोधयति इत्येकम् एवं देवा वै देवैजनम् अध्यवसाय दिशो न प्राजानन् देवाः देवैजनं यागशालाख्यं देशं सम्प्राप्य दिशः न प्राजानन् दिग्ज्ञानं तेषां नासीत् विज्ञानं देवहनां नास्ति इति कश्चित् अङ्गीकरोति वा मनुष्याणाम् अस्माकमेव काचित् ज्ञानं भवितुमर्हति देवानां दिग्ज्ञानं नास्ति इति इदं विलक्षणं भाति वस्तुतः तत्र अर्थः अङ्गीक्रियते चेत् तत् किं विश्वासः एव न भविष्यति तस्मिन् अर्थे अतः तेषां वाक्यानां स्वार्थे प्रतिपादनं न स्वार्थः यः अस्ति सः अत्यन्तं विरुद्धः अस्ति सः तत्र प्रामाण्यं नास्ति यस्मात् ईदृशस्य वाक्यस्य विवक्षितः अर्थः कश्चिदपि नास्ति तस्मात् इदं वाक्यम् अनित्यम् उच्यते अनित्यत्वं नाम किम् इति चेत् यद्यपि अनादित्वात् स्वरूपेण अनित्यत्वं नास्ति वेदस्य अनादित्वात् स्वतः तस्य अनित्यत्वमिति वक्तुं न शक्यते वेदस्य अनादित्वात् तर्हि अनित्यत्वमिति न किम् उच्यते इति चेत् तथापि धर्मावबोधनलक्षणस्य नित्यकार्यस्य असम्भवात् अनित्यैः काव्यकलापैः समानत्वात् अप्रमाणम् अनित्यं नाम अनित्यसदृशं भवति सा काव्यादिवाक्यानाम् अस्मासु प्रवर्तकत्वं नास्ति धर्मबोधकत्वं काव्यवाक्यानां नास्ति एवम् अर्थवादवाक्यानामपि तत्समम् यतोहि अनित्यवाक्यैः सह अस्ति अनित्यवाक्ये सदृशम् अस्ति वदः अर्थवादमन्त्रः
यद्यपि अनादित्वात् स्वरूपेण अनित्यत्वं नास्ति तथापि धर्मावबोधनलक्षणस्य नित्यकार्यस्य असम्भवात् अनित्यैः काव्यकलापैः समानत्वात् अप्रमाणम् इत्यर्थः। तत्र उच्यते कश्चिदपि अर्थः नास्ति इति न वक्तव्यं, कश्चन अर्थः स्वीकर्तव्यः। ननु उदाहृतानाम् अर्थवादानाम् अनुष्ठेये धर्मे प्रामाण्याभावेपि स्वार्थे प्रामाण्यम् अस्ति। नाम प्रवर्तकत्वं नास्ति। नाम अर्थवादवाक्यं श्रुत्वा तस्य अर्थम् अवगत्य सः अर्थः तादृशः अस्मान् प्रवर्तयति इति प्रवर्तकत्वं नास्ति, किन्तु ज्ञेयत्वं भवति इति मन्त्रः कश्चित्, तस्य मन्त्रस्य एवम् अर्थः अस्ति, तज्ज्ञानेन अपूर्वं जयते इत्यादिकं वदामः। अतः ये धर्मे प्रवर्तकत्वरूपं प्रामाण्यं नास्ति इति चेदपि प्रवर्तकत्वं नास्ति, अनुष्ठेये धर्मे प्रामाण्याभावेपि स्वार्थे प्रामाण्यमस्ति। तद् युज्यते वा न युज्यते इति चिन्ता अग्रे भवतु, किन्तु कश्चन अर्थः प्रतीयते खलु तत्र, तर्हि अनर्थक्यं नास्ति। सः अर्थः अस्मान् किं करोति इति अग्रे विचारयामः। प्रवर्तयति वा निवर्तयति वा प्रवृत्तिं न जनयति वा इत्यादिकम् अग्रे, किन्तु तस्य अर्थः इति कश्चिदस्ति खलु, यदस्ति तावता तोष्टव्यम्। अतः स्वार्थे प्रामाण्यं धर्मबोधनतया इतरकार्यप्रवर्तकत्वरूपेण प्रामाण्यमिति नास्ति, किन्तु स्वार्थे प्रामाण्यम् अस्ति तेषां मन्त्राणाम् इत्यभिप्रेत्य इत्यभिप्राये प्राप्ते द्वितीयं सूत्रं वदति शास्त्रदृष्टविरोधाच्च। तदुक्तरीत्या अर्थः न स्वीकर्तुं शक्यते भोः। नाम प्रवर्तकत्वं मास्तु, किन्तु केवलं कश्चन अर्थः अस्तु इति उच्यते खलु, सः कोऽपि अर्थः स्वीकर्तुं न शक्यते, विरोधः अस्ति। कथं विरोधः? त्रिविधः शास्त्रदृष्टविरोधाच्च। शास्त्रं नाम शासनकर्तृ, दृष्टं नाम लोकः, लौकिकी गतिः, शास्त्रञ्च दृष्टञ्च अनयोः समाहारः शास्त्रदृष्टम्। नाम उच्यमानः अर्थः शास्त्ररीत्या विरुद्धः, शास्त्रे तस्य निषेधः अस्ति इति हेतोः शास्त्रविरुद्धः अर्थः। कश्चन अर्थः दृष्टविरोधः, लोके ईदृशः अर्थः नैव सम्भवति, एवं न कश्चिदपि अङ्गीकरोति इति दृष्टविरोधः। तृतीयम् उभयं, शास्त्रेपि विरुद्धं, शास्त्रेपि निषेधः अस्ति तथा न कर्तव्यमिति, दृष्टेपि नाम लोकेपि तस्य युक्तता नास्ति। नाम यथा जलताडनं न कर्तव्यम् इति उभयत्र अस्ति। सामान्यतः अत्र शास्त्रनिषेधः नास्ति इति उच्यते, अविगीतत्वम् इत्यत्र, तत्रापि उच्यते न कुर्यान् निष्फलं कर्म इति। सामान्यशास्त्रेण जलताडनस्य नैष्फल्यात् तन्न कर्तव्यमिति निषेधः। लौकिकरीत्यापि अनेन किं फलं जायते तदनु, किमपि न जायते इत्यतः न कर्तव्यमिति लोकेपि तस्य प्रशंसां न कुर्वन्ति। दृष्टरीत्यापि विरोधाः, शास्त्ररीत्यापि एवम्। अत्र शास्त्र अनेन सूत्रे त्रिविधोऽपि विरोधः यथा, नाम शास्त्रञ्च दृष्टञ्च शास्त्रं समानशास्त्रदृष्टं, शास्त्रदृष्टञ्च शास्त्रदृष्टञ्च इत्यनयोः एकशेषे शास्त्रदृष्टाभ्यां विरोधात्
शास्त्रेण विरोधात् दृष्टेन विरोधात् शास्त्रदृष्टाभ्यां विरोधात् इति एकशेषे सति शास्त्रदृष्टविरोधात् इत्यस्य त्रयः अर्थाः सम्भाव्यन्ते। शास्त्रविरोधः, दृष्टविरोधः, शास्त्रदृष्टविरोधः इति त्रिविधः विरोधः अर्थवादेषु उपलभ्यते। कथम्? तथा हि तेनं मनः अमृतवादिनी वाक् इति किञ्चित् वाक्यम्। मनः तेन कर्तव्यम्, वाक् अमृतवादिनी। इदं चेत् तर्हि वाक् सर्वदा अमृतवादिनी एव चेत् नानृतं वदेत् इति कथं भवति? प्रतिषेधशास्त्रे अर्थवादेन एवम् अर्थः लभ्यते। या वाग् अस्ति सा सर्वदा अमृतवादिनी, यन्मनः तत् सर्वदा तेनम्। इदं सर्वदा स्थेनम् इति तु नास्ति खलु। मनः सर्वदा समीचीने कार्ये एव प्रवर्तते, गच्छति इति नास्ति। तत्तत् पुरुषाधीनं भवति। कदाचित् दुष्टमर्थं बोधयति, दुष्टे विषये रमते, किं रमते मनः, किन्तु सर्वदा तथा नास्ति। यदि सर्वदा एवमेव भवति चेत् तर्हि तस्य ततः स्वभावः भविष्यति। तर्हि अन्तर्वदनमेव तत् कार्यमिति चेत् नानृतं वदेति चेत् तन्नैव सम्भवति। कादाचित्तमिति हेतोः एव सत्यमेव वक्तव्यम्, अनृतं न वक्तव्यम्। किन्तु अनृतवादिनी वाक् इत्यनेन वाचः अनृतवादिनीत्वमेव भवति सर्वदा, अनृतवादित्वमेव इति चेत् तर्हि निषेधः व्यर्थः। अतः शास्त्रेण निषेधः अस्ति हेतोः शास्त्रविरोधः। तेन मनः अनृतवादिनी वाक् इति यः अर्थवादः, तस्य यः अर्थः, सः शास्त्रविरुद्धः अर्थः। द्वितीयम्, तस्मात् धूम एव अग्नेः दिवा ददृशे न अर्चिः। तस्माद् अर्चिरेव अग्नेः नक्तं दृशे न धूमः। अग्निहोत्रविषये प्रशंसार्थम् अयम् अर्थवादः। अग्नेः धूमः एव दिवा ददृशे, अर्चिः दिवा न ददृशे इति उच्यते। अर्चिः रश्मिः नाम ज्वालारूपं यद् अस्ति तत् दिवा न ददृशे, धूमः एव ददृशे, धूमः एव दृश्यते। एवं रात्रौ अर्चिरेव दृश्यते, धूमः न दृश्यते इति। न दृश्यते, इदं सम्यक् दृश्यते इत्यत्र क्लेशः नास्ति। धूमः सम्यक् दृश्यते, अर्चिः नैव दृश्यते इति वक्तुं न शक्यते। दृश्यते दिवापि अर्चिः, रात्रौ धूमः अपि दृश्यते, ईषदिव वा दर्शनं भवत्येव। किन्तु दृष्टस्य अर्थस्य विरोधः अस्ति। धूमः धूमः एव दृशे, अर्चिर्न ददृशे इति। धूम एव अग्नेर्दिवा दृशे न अर्चिः। धूमदर्शनमेव भवति इत्येतावन्न अर्चिषः निषेधोऽपि न अर्चिः। तस्मात् अर्चिरेव नक्तं अग्नेर्नक्तं ददृशे न धूमः। निषेधः कथं घटते? दिवा अहन्यपि अर्चिषः दर्शनं भवति, रात्रौ अपि धूमस्य दर्शनं भवति। सः दृष्टविरुद्धः अयमर्थः। अतः तेनं मनः अमृतवादिनी वाक् इत्यत्र शास्त्रविरोधः, अत्र दृष्टविरोधः अस्ति। एवं तथा न चैतद्विद्मो वयं ब्राह्मणा वा स्म अब्राह्मण इत्यत्रापि प्रत्यक्षविरोधः। वयं ब्राह्मणाः वा अब्राह्मणाः वा इति वयं न जानीमः, इदं कथं स्यात्?
ज्ञायते एव खलु स्वयम् अन्यथा आचरणं क्रियते इति चेत् अथवा उत्पत्तौ कश्चन क्लेशः जातः इत्येतत् तर्हि अन्येन न ज्ञायते चेत् स्वयं तु ज्ञायते। अन्यस्य विषये तु प्रसङ्गादेव प्रस्तावादेव सः जानाति, स्वयं ज्ञायते। अतः एव कर्मणि साक्षित्वम् अन्यस्य न, आत्मनः अपेक्षते। अहं शुद्धः वा, अहं सत्यवादी वा इति साक्षित्वम् आत्मनः अपेक्षते। आत्मा तु स्वयं तु अस्माभिः ज्ञायते सर्वं, किन्तु अत्र उच्यते अयं ब्राह्मणः वा अब्राह्मणः इति वयं न विद्मः। न चैतद् विद्मः वयं ब्राह्मणाः वा स्मः अब्राह्मणाः वा इति प्रत्यक्षतः ज्ञायते एव, किन्तु न ज्ञायते इति उच्यते। प्रत्यक्षविरोधः। एवं को हि तद्वेद यद्यमुस्मिन् लोके अस्ति वा न वा। नाम ज्योतिषोमेन स्वर्गकामो यजेत इति यत् फलम्, तत्र स्वर्गाख्यं फलम् मुस्मिन् लोके वस्तुतः स्वर्गः अस्ति वा न वा इति कः जानाति। स्वर्गरूपं फलम् उच्यते, स्वर्गोत्पत्तिर्भवति, तेन केन ज्ञायते। दृष्ट्यापि अस्ति इति वक्तुं न शक्यते, दृष्टतयापि। शास्त्रं तु वदति, किन्तु विरोधोऽपि दृश्यते। अतः शास्त्रदृष्टविरोधः। स्वर्गकामो यजेत इत्यशास्त्रे हि आमुष्मिकं फलं दृश्यते। आमुष्मिकं फलमिति किञ्चित् अस्ति वा न वा, तत्र फलदशायां तस्माभिः यागः कृतः इत्येतत् लोकान्तरे भवति। फलं तु अत्र तर्हि वस्तुतः तदस्ति इत्येव अस्मान् प्रवर्तयन्ति वा, अथवा वयं वञ्चिताः वा इत्यत्र शास्त्रदृष्टविरोधः। तस्मात् एवं विरोधः अस्ति इति हेतोः अर्थवादानाम् इति द्वितीयं सूत्रम्। प्राग्दृष्टति इत्यैव प्रतिसूत्रं दौर्बल्यं प्रतिपादयन्नेव अग्रिमं सूत्रम् उत्तारयति। भो सोरोदी इत्यादीनां निष्प्रयोजनत्वात्। तस्य अरोधि द्विदरोधि तद्रुतस्य रुद्रत्वम् इति रुद्रत्वज्ञानेन ईदृशरुद्रत्वज्ञानेन मम किञ्चित् फलं न जायते इत्यतः निष्प्रयोजनत्वं तस्य भवति। तेनं मनः इत्यादीनां विरोधात् अप्रामाण्यम्। नाम भवता यत्र यत्र क्लेशः जायते तत्र त्यजामः, किन्तु प्राग् उत्तरीत्यैव यस्मिन् मन्त्रे विरोधः तस्य मन्त्रस्य अनर्थक्यमेव वक्तव्यं, सर्वत्र सर्वेषां मन्त्राणाम् अनर्थक्यमापादयति इति यथा आपादनं तद् तत्रापि अर्थवादविषयेपि यः अर्थवादः शास्त्रविरुद्धः दृष्टविरुद्धः तस्य तादृश अर्थवादबोधकस्य वाक्यस्य अप्रामाण्यं भवति। यस्तु समीचीनः, नाम यत्र ईदृशः विरोधः नास्ति तेषां प्रामाण्यं वक्तुं शक्यते खलु इत्याशङ्कायां तृतीयं सोरोदीत्यादीनां निष्प्रयोजनत्वात् तेन मनः इत्यादीनां च विरोधात् अप्रामाण्येपि फलप्रतिपादकानाम् अर्थवादानाम् तदुभयवैलक्षण्यात् विरोधाभावात् निष्प्रयोजनत्व अभावात् प्रयोजनं विधीयते इति हेतोः अस्तु प्रामाण्यम् इत्याशङ्क्य उत्तरं सूत्रयति। तथा फलाभावात्। आमुष्मिकविषये आमुष्मिकं फलं यत्र अर्थवादेन अभिधीयते तत्र ईदृशं फलं नैव सम्भवति अस्माभिः सम्यक् ज्ञायते। वञ्चनार्थमेव इदं प्रोक्तं यतः वयं जानीमो वा लोकान्तरे अस्ति वा न वा इति इत्यतः विरोधः स्फुटः प्रतीयते।
किन्तु ऐहिकं फलं यत्र उपदिश्यते तत्र वयम् एवं जानीमः तर्हि इदं तु फलं सम्भवति इति। किन्तु यथा आमुष्मिकविषये अविद्यमानम् उच्यते इति एवम् ऐहिकं फलमपि अविद्यमानमेव अर्थवादेन उच्यते। अतः आमुष्मिकफलवदेव ऐहिकमपि फलं द्रष्टव्यम् तथा फलाभावात् ऐहिकस्यापि तत्त्वं द्रष्टव्यं तत्सादृश्यं द्रष्टव्यम् अविद्यमानमेव उच्यते इति हेतोः ऐहिकफलबोधकानामपि अर्थवादानाम् अप्रामाण्यम् अङ्गीकर्तव्यम्। किमर्थम् ऐहिकं तु फलं सम्भवति खलु इति चेत् न तत्रापि क्लेशः अस्ति। यथा मानान्तरविरुद्धम् अर्थवादैः उक्तं फलं तथा फलमपि अविद्यमानमेव तैः उच्यते। ऐहिकं फलमपि अविद्यमानमेव तैः उच्यते। तत्र उदाहरणं तथा हि गर्गत्रिरात्रं प्रकृत्य श्रूयते शोभते अस्य मुखं य एवं वेद। गर्गत्रिरात्राख्यः यः चतुर्विशेषः यागविशेषः तत्प्रतिपादकग्रन्थस्य अध्ययने सति तस्य मुखं शोभते इत्युक्तम्। प्रष्टुरयमाशयः किं पठनमात्रेण कस्यचित् मुखशोभा वर्तते। एवं नैव सम्भवति भोः। भर्तृहरि अपि प्रभुर्गतपरायणः सतत करो विगतवारिजं मुखमनक्षरं स्वाकृतेः। प्रभुर्धनपरायणः सततदुर्गतः सज्जनः कृपाङ्गणगतः खलो मनसि सप्तशल्यान्ये इति शशी दिवसधूसरः दलितयौवनः करो विगतवारिजं मुखमनक्षरं स्वाकृतेः इति श्लोकविषये कस्यचित् सौन्दर्यमस्ति इत्येतावता न सः तस्य बुद्धिमत्ता नास्ति। यस्तु द्रष्टुं सुन्दरः दृश्यते किन्तु मुखम् अनक्षरमस्ति तदस्मत् क्लेशजनकम् इत्युक्तवान्। एवं रीत्या कस्यचित् पठनेन शोभा वर्तते। तत्रापि सर्वत्र न गर्गत्रिरात्रपठने शोभते चेत् तर्हि किं ततः प्राक् तस्य सौन्दर्यं नासीत् तदनन्तरं भविष्यति चेत् कश्चित् अङ्गीकरोति वा। शोभते अस्य मुखे ये एवं वेद इति। एवं दर्शपूर्णमासयोः वेदान्तः प्रकृत्य श्रूयते आस्य प्रजायां वाजी जायते य एवं वेद। प्रजायां वाजी जायते अन्न समृद्धः उत्पद्यते। इतः परम् उत्पत्स्यते सः तस्य समृद्ध्यादिकमस्ति इति इदानीमेव वक्तुं शक्यते वा। तर्हि यो यः दशपूर्णमासे विरति तस्य गृहे नाम देवप्रसादात् स्यात् किन्तु अर्थवादानां प्रामाण्यं सति तस्यापि दुर्भिक्षता न स्यात् समृद्धिरेव स्यात् किन्तु अर्थवादस्तु एवमस्ति। न च वयं वेदितॄणां तत्फलम् उपलभामहे। यः गर्गत्रिरात्रं पठति तस्य तत्फलं मुखशोभा जाता वा इति वयं न उपलभामहे। इति उपलब्धिः नास्ति। प्राग्मुखं यादृशमासीत् तादृशमेव इदानीमपि अस्ति। अतः आमुष्मिकं फलम् अस्ति वा न वा इति विरोधः एव भवति। तद्विरोधात् आमुष्मिकविषये संशयसम्भवे ऐहिकं तु सर्वत्र भवत्येव जायते एव इत्यपि वक्तुं न शक्यते। ऐहिकविषयेपि तथा त्वं
अविद्यमानमेव कदाचित् उच्येत यथा आमुष्मिकम् अविद्यमानम् उच्यते इति एवम् ऐहिकविषये अपि ऐहिकफलविषये अपि अविद्यमानमेव फलम् अनेन अविधीयेत इति आशङ्का। ननु ऐहिकफलवाक्यानां विसंवादात् अप्रामाण्येति आमुष्मिकफलवाक्यानाम् अस्तु प्रामाण्यम्। पुनः विपरीतं गच्छति। तर्हि आमुष्मिकविषये उक्तमेवस्ति खलु इति चेत् न वैलक्षण्यमस्ति। आमुष्मिकफलविषये तादृशं फलम् अस्ति न वा तव संशयः न निराकर्तुं शक्नोति नापि अङ्गीकर्तुं शक्नोति। स्वर्गाख्यं फलं ज्योतिषोमयागस्य इति चेत् एवं स्वर्गरूपं फलं सत्यम् इति वक्तुं न शक्यते यतोहि तदर्थं सत्यदर्शनमपेक्षते। अतः स्वर्गस्य अङ्गीकारः न भवति। यथैव अङ्गीकारो न भवति एवं निराकरणमपि न सम्भवति। मया दृष्टं ज्योतिषोमेन स्वर्गः न जायते इति कश्चित् दृष्ट्वा वक्तुं शक्नोति वा न शक्नोति आमुष्मिकम् इत्यतः तत्र निराकरणमपि न सम्भवति अङ्गीकारोऽपि न सम्भवति अन्ततः संशये प्रतिष्ठति। तत्र तु त्वया एवं विश्वासः कर्तव्यः वेदस्य प्रामाण्यमस्ति इति हेतोः वेदेन उच्यमानं फलम् अवश्यं जायते इति विश्वासः क्रियते चेत् आमुष्मिकफलवाक्ये क्लेशः नास्ति। ऐहिकफलवाक्ये निराकरणं सम्भवति। अस्य मुखशोभा न जायते मया दृष्टम् इति वक्तुं शक्यते। अतः विसंवादः ऐहिकफलवाक्ययोः आमुष्मिकफलवाक्ये विसंवादः संशयः भवति। अतः ऐहिकं फलं मास्तु आमुष्मिकं स्वीकुर्मः पुनः। तत्र संशयः एव आसीत् तत्र संशयस्य तु निवारणार्थमेव शास्त्रं जायते एव फलम् इत्यतः तत्र पुनः आमुष्मिकविषये एवं वक्तुं न शक्यते न जातं फलम् इति ऐहिके तु वक्तुं शक्यते। अतः ननु ऐहिकफलवाक्यानां विसंवादात् अप्रामाण्येति आमुष्मिकफलवाक्यानाम् अस्तु प्रामाण्यम् इत्याशङ्काः। अन्यानुत्सत्यात् आमुष्मिकफलवाक्यानां प्रामाण्यं चेत् बहूनां वाक्यानाम् आनर्थक्यं भवति। बहूनां कर्मणाम् आनर्थक्यं भवति। कथम्? एवं हि श्रूयते पूर्णाहुत्या सर्वान् कामान् अवाप्नोति पशुबन्धयाजी सर्वान् लोकान् अभिजयति तरति मृत्युं तरति पाप्मानं तरति ब्रह्महत्यां योश्वमेधेन यजते य उचैनम् एवं वेद। या पूर्णाहुतिः पूर्णाहुतिव सर्वानां कामानाम् आप्तिः बोधिता पूर्णाहुत्या सर्वान् कामान् अवाप्नोति। पशुबन्धयाजिनः सर्वलोकजयः फलत्वेन प्रतिपादितः। पशुबन्धयाजी सर्वान् लोकान् अभिजयति। अश्वमेधकरणमेव इति नास्ति अश्वमेधज्ञानेनैव तरति मृत्युं मृत्युं तरति तरति पाप्मानं स्वकीयान् पापान् अपनुदति अपनोदति तरति ब्रह्महत्यां महापातकेष्वपि महापातकादपि विमुक्तिः सम्भाव्यते। तत्र अश्वमेधयागकरणमेव इति न यः यौचैनमेवं वेद अश्वमेधयागं यः वेद तस्यापि कीदृशं फलं जायते इत्युक्तम्। तत्र अज्ञाधेयगतया पूर्णाहुत्या सर्वकामप्राप्तेः अन्यानि अग्निहोत्रादीनि उत्तरकालीनानि अनर्थकानि स्युः। पूर्णाहुत्या सर्वकामावाप्तिः इति चेत् अस्य वाक्यस्य प्रामाण्यं यो यः कामः सर्वै पूर्णाहुत्यैव सिद्ध्यति तर्हि अन्यस्य कर्मणः अपेक्षैव नास्ति। अज्ञाधेयगतया पूर्णाहुत्यैव सर्वकामप्राप्तेः
अन्यानि अग्निहोत्रादीनि उत्तरकालीनानि अनर्थकानि तानि नैव कर्तव्यानि स्युः। तथा निरूढपशुबन्धानुष्ठानेन सर्वलोकाभिजयात् ज्योतिष्ठोमादीनाम् अनर्थक्यम्। वर्षपूर्णमादि तदनन्तरं वार्षिकं प्रत्येकं पशुबन्धं कुर्यात् प्रतिवर्षं तदनन्तरं सोमेन यजेत। किन्तु सोमयागात् प्राग्भावी यः पशुबन्धयागः तेन यागेनैव सर्वलोकाभिजयः भवति चेत् सर्वलोकान्तर्गतस्वर्गस्यापि देहः सिद्धः एव इति हेतोः तदर्थं ज्योतिषमस्य अनुष्ठानं व्यर्थमस्य। विरोधपशुबन्धानुष्ठानेन सर्वलोकाभिजयात् ज्योतिष्ठोमादीनाम् आरप्स्यते। एवम् अध्ययनकालीनैव अश्वमेधवेदनेन ब्रह्महत्यादितरणात् तदनुष्ठानस्य व्यर्थं स्यात्। क्षत्रियस्यापि अध्ययनमस्त्येव, तर्हि क्षत्रियेण अश्वमेधः कर्तव्यः एव इति न स्यात्। अश्वमेधपठनम् एव पर्याप्तम्। यतः यत् फलं यागस्य तदेव फलं यागप्रतिपादकग्रन्थ अध्ययनस्यापि अस्ति यौ चैनमेवं वेद इति। अतः ब्रह्महत्यादितरणम् अश्वमेधज्ञानेनैव भूषति इति हेतोः तदनुष्ठानं व्यर्थं स्यात्। तस्मात् सामुष्मिकफलवाक्यानामपि अप्रामाण्यं कल्पते। ऐहिके विसंवाददर्शनात् सामुष्मिके अन्यानर्थक्यात् सामुष्मिकानां फलवाक्यानामपि अप्रामाण्यं कल्पते। अतः अर्थवादेषु यद्यत् फलबोधकानि वाक्यानि दृश्यन्ते प्रवर्तकानि तु विधिवाक्यानि भवन्ति। विधिशेषः अर्थवादस्य इति अर्थवादेन फलोत्पत्तिः फलप्रतिपादकानि चेत् सर्वेषाम् अनर्थक्यम्। ऐहिकफलबोधकानामपि तथैव आमुष्टिकफलबोधकानामपि वाक्यानां तुल्यत्वम् वैयर्थ्यम् इत्याशङ्कायाम् अस्तु उक्तरीत्या यत्र फलमुच्यते तस्य अप्रामाण्यम् इत्यस्ति। विशेषणतदैव न कर्तव्यः, यतोहि उभयोरपि अप्रामाण्यं प्रदर्शितम्। ऐहिकफलवाक्यस्यापि अप्रामाण्यम् आमुष्टिकफलवाक्यस्यापि अप्रामाण्यम् त्वम्। तर्हि यत्र निषेधः उच्यते तस्य प्रामाण्यम्। निषेधबोधकः अर्थवादः तस्य प्रामाण्यमस्ति इत्याशङ्क्य निषेधबोधकानामपि प्रामाण्यं नास्ति इत्यर्थम् आरभते। अभागी प्रतिषेधः। भागः अस्य अस्ति भागी न भागी अभागी, अभागिनः प्रतिषेधः अभागी प्रतिषेधः। निषेधः यः उच्यते तस्यापि सम्पूर्णं प्रामाण्यमस्ति इति वक्तुं न शक्नुमः। क्वचित् अप्राप्तस्य निषेधः, यथा न पृथिव्याम् अग्निश्चेतव्यः नान्तरिक्षे न दिवि इत्यत्र अग्निचयनं पृथिव्यां न कर्तव्यं, न अन्तरिक्षे न कर्तव्यं, दिवि न कर्तव्यम् इति निषेधः। तत्र पृथिव्याम् अग्निः न चेतव्यः इत्यत्र किञ्चित् प्राप्तिरस्ति। नान्तरिक्षे न दिवि नाम अन्तरिक्षे चयनं कथं भवति? पुस्तकादिस्थापनम् अन्तरिक्षे सम्भवति वा? तर्हि कथं सम्भवति? तर्हि इदं वाक्यं ज्ञात्वैव वयं निषेधः अस्ति इति हेतोः निवृत्ता भवेम वा? ततः वयं जानीमः अन्तरिक्षे न सम्भवति पृथिव्यामेव। किन्तु निषेधः अस्ति नान्तरिक्षे न दिवि इत्यत्र अन्तरिक्षस्य च दिवश्च प्रतिषेधभागित्वं नास्ति। तत्र चयनप्रसङ्गस्यैव अभावः। एवमेव न सम्भवति तर्हि निषेधत्वम्। अतः निषेधबोधकानामपि अर्थवादानां प्रामाण्यं न सिद्ध्यति। फलबोधकम् अर्थवादकमपि अप्रमाणम्, अर्थवादोपि अप्रमाणम्, निषेधबोधकोऽपि तथा। तर्हि आख्यायिकाः सन्ति तत्र तासां प्रामाण्यमस्ति इत्याशङ्क्य तदर्थमपि दोषमापादयति। अनित्यसंयोगात्
अयं हेतुः एव तत्र मन्त्रविषयेऽपि दृष्टः। कस्यचित् राज्ञः आख्यायिका काचित् तत्र प्रस्तुयते चेत् तस्य राज्ञः प्राक् सा आख्यायिका न स्यात्। तर्हि अनित्यस्य राज्ञः प्रशंसा न श्रुतिः आख्यायिका तत्र उच्यते चेत् तर्हि अनित्यत्वं भवति मन्त्राणाम्। अनित्येन पुरुषेण संयोगः तेषाम् अप्रामाण्यम्। अनित्यसंयोगात् बबरादिरूपेण अनित्येन अर्थेन संयोगः अस्ति, संयोगे सति अस्य वाक्यस्य ततः पूर्वमभावात् कालिदासादिवाक्यवत् पौरुषेयत्वं प्रसिद्ध्येत। अतः फलबोधकानामपि प्रामाण्यं नास्ति, आमुष्मिकफलबोधकानां न प्रामाण्यम्, ऐहिकफलबोधकानां न प्रामाण्यम्, निषेधस्य न प्रामाण्यम्, आख्यायिकायाः अपि न प्रामाण्यम् इत्यतः अन्ततः अर्थवादस्य प्रामाण्यं नास्ति। किं बहुना सर्वथापि नास्त्येव अर्थवादानां प्रामाण्यम् इति पूर्वपक्षः। एवं पूर्वपक्षे स्थिते सिद्धान्तसूत्र इति विधिनात्मेकवाक्यत्वात् स्तुत्यर्थेन धीनां स्युः इत्यारभ्य सिद्धान्तबोधकानि सूत्राणि सन्ति। यथा पूर्वम् अस्माभिः सः चिन्तनीयानि भवन्ति तानि सूत्राणि इत्युक्त्वा अद्यतनं चिन्तनं तत्र समापयेत्। मुक्तिनिश्वसितुं वेदाः योगेदेभ्योऽखिलञ्जगतो निर्ममे तमहं वन्दे विद्यातीर्थमहेश्वरम्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्। श्रीरामकृष्णार्पणमस्तु। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।